नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणन्तं नमामि रोगापहारं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोधबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययन्तं नमामि नित्यक्षरमक्षरन्तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि।